ऐं ह्रीं क्लीं सप्तासरा तवमग्निरद्विपदां नाथं ऋतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः। ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते। ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति। ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च याम्। ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन। ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति। ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति। ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः। ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः। ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं ऋतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः। ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते। ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति। ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च याम्। ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन। ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति। ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति। ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः। ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः। ऐं ह्रीं क्लीं सप्त आसरा
तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः
ऐं ह्रीं क्लीं सप्तासरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं
रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः
ऐं ह्रीं क्लीं सप्तासरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनी त्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुग्धदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनी त्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुग्धदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः।
ऐं ह्रीं क्लीं सप्तासरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा
तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः
प्रधानसर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानसर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः।
ऐं ह्रीं क्लीं सप्तासरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः। ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते। ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति। ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च याम्। ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन। ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति। ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति। ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः। ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः। ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः। ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते। ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति। ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च याम्। ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन। ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति। ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति। ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः। ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः।
ऐं ह्रीं क्लीं सप्तासरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः
ऐं ह्रीं क्लीं सप्तासरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा
तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुग्धदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुग्धदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा
तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्ययः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्ययः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा
तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुग्धदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं हि देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुग्धदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा
तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुर्व्यजः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वं देवयोनिरपाम्पते ऊर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपदः सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसुरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः ऐं ह्रीं क्लीं सप्त आसरा तवमग्निरद्विपदां नाथं
रेतोधा कामदीपनः प्रधानः सर्वभूतानां जीवानां प्रभुरव्ययः ऐं ह्रीं क्लीं सप्त आसरा अमृतास्यत्विनीत्वंहि देवयोनिरपाम्पते उर्जनं हरिमे सर्वं तीर्थराज नमोऽस्तु ते ऐं ह्रीं क्लीं सप्त आसरा इदं पृथिवी सप्तद्वीपेन व्याप्तं भवति तत्सप्तद्विपद सप्तसागरेण भिन्नं करोति ऐं ह्रीं क्लीं सप्त आसरायै जम्बूक्वलाशामल्यकुश क्रौञ्च च शाकपुष्करञ्च इदं सप्तद्वीपम् अनुक्रमेण लवण इक्षररसरां च ऐं ह्रीं क्लीं सप्त आसरायै घृतदधिदुक्तदधा जलसागरेण पृथक् करोति इदं सागरं सर्वदुःखानि पापं च शोचयित्वेन ऐं ह्रीं क्लीं सप्त आसरायै सूर्यस्य तापसहायकत्वेन अमृतवर्षां करोति इदं रक्षाकरी स्वभावेन पीता भवति ऐं ह्रीं क्लीं सप्त आसरायै तथा शोणकारी च भावेन मातानां च भवति एतत् सप्तमातां सर्वसृष्टिजीवस्य धारणं प्रियं करोति ऐं ह्रीं क्लीं सप्त आसरायै एतमातृभावस्य स्मरणमात्रेण सर्वसुखं प्राप्नोति वन्ध्यां पुत्रं च लाभते दारिद्र्यं धनाढ्यं च भवति गुरुस्वामी सान्निध्यं तथा मातृपितृप्रेमभावलं च लभते नात्र संशयः ऐं ह्रीं क्लीं सप्त आसरायै नमो नमः।